श्रीरुद्राभिषेकम्। ॐ नमो भगवते रुद्राय। नमस्ते रुद्रमन्यव उतोत इषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः। यात इषुः शिवतमा शिवम् बभूवते धनुः। शिवा शरव्या जातवतया नो रुद्रमृडया। या ते रुद्रशिवा तनोरघोरा पापकाशिनी। तया नस्तनुवासन्तमया गिरिशन्ताभिजागशीः। या विशुङ्गिरिशन्तहस्ते बिभर्ष्यस्तवे। शिवाङ्गिरित्रताम् कुरुमाहि गुंसेः पुरुषम् जगत्। शिवेन वचसा त्वा गिरिशाच्छा यथा नः सर्वमिज्जगदयक्ष्मगुम् सुमना असत्। अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषग्। अहीगिश्च सर्वाञ्जम्भयन् सर्वाश्च यातु धान्यः। असौ यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः। ये चैमागुम् रुद्रा अभितो दिक्षु श्रुताः सहस्रशो वैशागुम् जेडजीमहे। असंयो वसर्पतिनीलग्रीवो विलोहितः। उतैनम् गोपा अदृशन्नदृशन्नुदहार्यः। उदैनम् विश्वा भूतानि सदृष्टो मृडजातिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेढुषे। अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः। प्रमुञ्चधन्वनस्त्वमुभयोरात्रियोज्याम्। याश्च ते हस्त इषवः पराता भगवो वपा। अवदत्यधनस्त्वगुम् सहस्राक्षशतेषु ते। निशीर्य शल्यानाम् मुखा शिवो नः सुमना भवा। विज्यम् धनुः कवर्दिनो विशल्यो बाणवागुम् उता। अनेशन्नस्येषव आभुरस्य निषङ्गचिः। या ते हेतुर्मेढुष्टमहस्ते बभूवते धनुः। तयास्मान् विश्वतस्त्वमयक्ष्मजा परिभुजा। नमस्ते अस्त्वायुधायानादताय धिष्णवे। उपाभ्यामुतते नमो बाहुभ्याम् तव धन्वने। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अथो य इषुधिस्तवारे अस्मन्निधेहितम्। नमो हिरण्यबाहवे सेनान्ये दिशाम् च पतये। नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पतये। नमो नमः सस्तिञ्जराय कृषीमते पथीनाम् पतये। नमो नमो बभ्रुषाय विव्याधिनेन्नानाम् पतये। नमो नमो हरिकेशायोपवीतिने पुष्टानाम् पतये। नमो नमो भवस्य हेत्ते जगताम् पतये। नमो नमो रुद्राय तताविने क्षेत्राणाम् पतये। नमो नमः सूताय हन्त्याय वनानाम् पतये। नमो नमो रोहिताय स्थपतये वृक्षाणाम् पतये। नमो नमो मन्त्रिणे वाणिजाय कक्षाणाम् पतये। नमो नमो भुवन्तये वारिवस्कृताय औषधीनाम् पतये। नमो नम उच्चैर्घोषाय क्रन्दयते पत्कीनाम् पतये। नमो
नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिने सेनानां पतये नमो नमो निषङ्गिन इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः शृगावेभ्यो जिघागुं सद्भ्यो मुष्णताम् पतये नमो नमोऽसि मद्भ्यो नक्तञ्जरभ्यः प्रगृन्तानाम् पतये नमो नमः उष्णीषिणे गिरिचराय कुलुञ्चानाम् पतये नमो नम इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्य